अथ एकविंशोऽध्यायः। अथ आश्विन कृष्ण एकादशी कथा। युधिष्ठिर उवाच कथयस्व प्रसादेन ममाग्रे मधुसूदन आश्विने कृष्णपक्षे तु किं नाम एकादशी भवेत्। श्रीकृष्ण उवाच अश्विनस्यासिते पक्षे इन्दिरा नाम नामतः तस्या व्रतप्रभावेण महापापं प्रणश्यति अधो योनिगतानां च पितॄणां गतिदायिनीं शृणुष्वावहितो राजन् कथां पापहरां परां यस्या श्रवणमात्रेण वाजपेयफलं लभेत् पुरा कृतयुगे राजा बभूव रिपुसूदनः इंद्रसेन इति ख्यात पुरीं माहिष्मतीं प्रति सराज्यं पालयामास धर्मेण यशसान्वितः पुत्रपौत्र समायुक्तो धनधान्य समन्वितः माहिष्मत्यधिपो राजा विष्णुभक्तिपरायणः जपन् गोविन्दनामानि मुक्तिदानी नराधिपः कालं नयति विधिवत् अध्यात्मस्य विचिन्तकः एकस्मिन् दिवसे राज्ञी सुखासीने सदुगते अवतीर्यागमन् धीमान् अम्बरान् नारदो मुनिः तमागतमधिप्रेक्ष्य प्रत्युत्थाय कृताञ्जलि पूजयित्वार्घ्यविधिना चासने सन्निवेशयत् शुकोपविष्टः स मुनिः प्रत्युवाच नृपोत्तमम् कुशलं तव राजेन्द्र सप्तस्वङ्गेषु वर्तते धर्मे मतिर्वर्तते ते विष्णुभक्तिरतिस्तथा इति वाक्यं तु देवर्षे श्रुत्वा राजा तमब्रवीत्। राजोवाच त्वत्प्रसादान् मुनिश्रेष्ठ सर्वत्र कुशलं मम अद्य क्रतुक्रिया सर्वा सफलास्तव दर्शनात् प्रसादं कुरु विप्रदसे बृह्यागमनकारणम् इति राज्ञो वचः श्रुत्वा देवर्षिर्वाक्यमब्रवीत्। नारदोवाच श्रूयतां राजशार्दूल मद्वचो विस्मयप्रदं ब्रह्मलोकादहं प्राप्तो यमलोकं नृपोत्तम समनेनार्जिता भक्त्या उपविष्टो वरासने धर्मशीलः सत्यवांस्तु भास्करं समुपासते बहुपुण्यप्रकर्ता च व्रतवैक्लव्यदोषतः सभायां श्राद्धदेवस्य मया दृष्टः पिता तव कथितस्तेन सन्देशस् तं निबन्धं जनेश्वर इन्द्रसेन इति ख्यातो राजा माहिष्मति प्रभुः तस्याग्रे कथय ब्रह्मन् स्थितं मां यशसन्निधौ केनापि चान्तरायेण पूर्वजन्मोद्भवेन वै स्वर्गं प्रेषय मां पुत्र इंदिरा व्रतदानतः इत्युक्तोऽहं समायात समीपं तव पार्थिव पितुः स्वर्गतये राजन् इंदिरा व्रतपाचर तेन व्रतप्रभावेण स्वर्गं यास्यति ते पिता। राजोवाच कथयस्व प्रसादेन भगवन् इंदिरा व्रतं विधिना केन कर्तव्यं कस्मिन् पक्षे तिथौ तथा। नारदोवाच शृणो राजन् हितं वच्मि व्रतस्तस्या विधिं शुभम् अश्विनस्यासिते पक्षे दशमी दिवसे शुभे प्रातः स्नानं प्रकुर्वीत श्रद्धायुक्तेन चेतसा ततो मध्याह्नसमये स्नानं कृत्वा बहिर्जले पितॄणां प्रीतये श्राद्धं कुर्यात् श्राद्धसमन्वितः एकभुक्तं ततः कृत्वा रात्रौ भूमौ शयित च प्रभाते विमले जाते प्राप्ते चैकादशी दिने मुखप्रक्षालनं कुर्यात् दन्तधावनपूर्वकम् उपवासस्य नियमं गृह्णीयात् भक्तिभावतः अध्यस्थित्वा निराहार सर्वभोगविवर्जितः स्वभोक्षे पुण्डरीकाक्ष शरणं मे भवाच्युत इत्येवं नियमं कृत्वा मध्याह्नसमये तथा सालग्रामशिलाग्रे तु श्राद्धं कृत्वा यथाविधि भोजयित्वा द्विजान् शुद्धान् दक्षिणाभिषु पूजितान् पितृशेषं समाघ्राय गवे दद्याद् विचक्षणः पूजयित्वा ऋषिकेशं धूपगन्धादिभिस्तथा रात्रौ जागरणं कुर्यात्
केशवस्य समीपतः ततः प्रभातसमये सम्प्राप्ति द्वादशे दिने अर्चयित्वा हरिं भक्त्या भोजयित्वा द्विजानथ बन्धुतौ मित्रपुत्राद्यै स्वयं भुञ्जीतवाग्यतः अनेन विधिना राजन् कुरुपतमतीन्द्रियः विष्णुलोकं प्रयास्यन्ति पितरस्तव भूपते इत्युक्त्वा नृपतिं राजन् मुनिरन्तर्धीयतः यथोक्तं विधिना राजा चकार व्रतमुत्तमम् अन्तःपुरेण सहित पुत्रभृत्य समन्वितः कृते प्रेततु कौन्तेय पुष्पवृष्टिरभूद्दिवः तत्पिता गरुडारूढो जगाम विश्वमन्दिरम् इन्द्रसेनोऽपि राजर्षि कृत्वा राज्यमकण्टकम् राज्यं निवेश्य तनयं जगाम त्रिदिवं स्वयम् इन्दिरा व्रतमाहात्म्यं तवाग्रे कथितं मया पठनात् श्रवणात् अस्य सर्वपापै प्रमुच्यते भुक्तव्यः निखिलान् भोगान् विष्णुलोके वशे चिरम् इति श्री भविष्योत्तरपुराणे श्रीकृष्णार्जुन संवादे आश्विन कृष्ण एकादशी माहात्म्यं समाप्तम्। समाप्तम्। अब माघमा समाप्तम् है। वैशाखको समाप्तम्।